वंदे भारत मातरम। मान्याः शिक्षकमहोदयाः, मित्राणि च सर्वेभ्यः नमस्कारः। अद्य अस्माकं देशस्य भारतस्य स्वातन्त्र्यदिनोत्सवः अस्ति। सर्वेभ्यः स्वातन्त्र्यदिनस्य शुभाशयाः। अहं प्रणम्या भट्ट भारतस्य महत्त्वस्य विषये वदामि। उत्तरं यत् समुद्रस्य हिमाद्रैश्चैव दक्षिणं तद्वर्षं भारतं नाम भारती यत्र सन्ततिः। The land which is spread to the north of the ocean and to the south of the Himalayas is known to be Bharatam. भारतम् अस्माकं देशः। भा इति शब्दस्य ज्ञानम् इति अर्थः। भारतं सर्वदा ज्ञाननिरतम् अर्थात् प्रकाशितम् अस्ति। देशः अस्माकं रक्षणं करोति। देशः सुरक्षितः अस्ति चेत् वयमपि सुरक्षिताः। देशः समृद्धः अस्ति चेत् वयमपि समृद्धाः भवामः। अतः अस्माकं देशः विकसितः भवतु, सुसम्पन्नः भवतु, समर्थः भवतु इति अस्माकम् आशा अस्ति। शक्तिसमृतं युक्तिसमृतं शक्तियुक्तिसमृतं भवतु भारतं। भारतं भारतं भवतु भारतं। भारतस्य ध्वजः त्रिवर्णध्वजः अस्ति। तत्र केसरवर्णः त्यागस्य शौर्यस्य च संकेतः, श्वेतवर्णः शान्तिसंकेतः, हरितवर्णः समृद्धिसंकेतः, चक्रं कर्तव्यं धर्मं च बोधयति। वयं राष्ट्रध्वजं नमामः। जयतु भारतं, जयतु संस्कृतं। वन्दे मातरम्। धन्यवादः।